नमो नमः। प्रातः स्मरणीय परम पूज्य गुरु जी के चरणों में मैं नमन अर्पित करता हूँ। मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आप सभी विद्वज्जन सभी छात्र छात्राओं का हार्दिक स्वागत एवं अभिनंदन करता हूँ। यदि मेरे चैनल पे पहली बार आए हों तो मेरे चैनल को आप सब्सक्राइब लाइक कर लें, जिससे संस्कृत के सभी ग्रंथों का पंक्तिशः अध्ययन और विशिष्ट व्याख्यानों को आप सुन सकें। संस्कृत के प्रचार प्रसार के लिए वीडियो को अधिक से अधिक शेयर करें, जिससे सभी संस्कृतानुरागियों को इसका लाभ मिल सके। आज के परम विशिष्ट वक्ता का मैं संस्कृत सौर्यम चैनल में हृदय से उनका स्वागत एवं अभिनंदन करता हूं। आइए हम एक विशिष्ट व्याख्यान की तरफ चलते हैं। धन्यवाद। ध्येयं सदा परिभवघ्नमभीष्टदोहं तीर्थास्पदं शिवविरञ्चिनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपोतं वन्दे महापुरुषते चरणारविन्दं वन्दे महापुरुषते चरणारविन्दम्। अद्य अत्र विचारणीयः विषयो वर्तते रसगंगाधरे काव्यस्वरूपम्। काव्यस्य यावन्ति लक्षणानि सन्ति तत्र शब्दार्थयोः उभयोः सन्निवेशः वर्तते, किन्तु सन्निवेशस्य रीतौ भेदः अस्ति। भामहादयः शब्दार्थयोः समानरूपेण निवेशं कुर्वन्ति। तेषां मते विशिष्टौ शब्दार्थौ काव्यम्, किन्तु अपरे आचार्याः अर्थस्य निवेशं विशेषणत्वेन विदधति, विशेष्यत्वेन शब्दस्य निवेशः विधीयते। एकं तृतीयमपि मतं भामहस्य वचनेन प्रतीयते यत् अर्थः एव विशेष्यत्वेन निविष्टः आसीत्, तेन तेषां मते शब्दप्रतिपाद्यः अर्थविशेषः काव्यम् इति प्रतीयते। अस्तु, अत्र विचारणीयं वर्तते रसगंगाधरस्य काव्यलक्षणम्। अस्मिन् लक्षणे शब्दः विशेष्यत्वेन निवेशितः, अर्थश्च तद्विशेषणत्वेन निवेशितो वर्तते। साहित्यदर्पणकृता लक्षणं प्रोक्तं वाक्यं रसात्मकं काव्यम्। अस्यैव लक्षणस्य किंचित परिष्कृतं रूपं वर्तते रसगंगाधरकारस्य काव्यलक्षणम्।
रसाभिव्यंजकम वाक्यम काव्यम इति साहित्य दर्पण निरूपित काव्य लक्षणस्य निष्कर्षः संपद्यते। तत्रार्थद्वारा व्यंजकत्वं वाक्ये समायाति। रसगंगाधरकारः रमणीयार्थ प्रतिपादकः शब्दः काव्यम् इति ब्रूते। अत्र शब्दशब्देन वाक्यरूपः एव शब्दः ग्राह्यः। पदरूपस्य शब्दस्य ग्रहणे तु संगतिः न भवति। शब्दशब्दस्य प्रयोगः मुख्यः प्रयोगः वाक्ये एव दृश्यते। अतएव आप्तवाक्यं शब्दः इति वाक्यमेव शब्दप्रमाणत्वेन प्रतिपादितं वर्तते। अन्यत्र अत्र रमणीयार्थक प्रतिपादक शब्दः इति वर्तते लक्षणांशः। लक्ष्यांशः वर्तते शब्दः। लक्ष्यतावच्छेदकं शब्दत्वम् अस्ति। लक्ष्यतावच्छेदकम् अत्र काव्यत्वं वर्तते। काव्यं वर्तते लक्ष्यं, लक्षणम् अस्ति रमणीयार्थ प्रतिपादक शब्दः। तो रमणीयार्थ प्रतिपादक शब्दत्वं वर्तते लक्षणं, काव्यत्वम् अस्ति तत्र धर्मविधया लक्ष्यम्। अस्मिन् लक्षणे शब्दशब्दस्य निवेशः यदि न क्रियते तदा रमणीयार्थ प्रतिपादकं काव्यं, काव्यशब्दवाच्यं तद्वस्तु यद्वस्तु रमणीयार्थस्य प्रतिपादकं स्यात्। तर्हि रमणीयार्थ प्रतिपादिकायां चेष्टायाम् अतिव्याप्तिः भवति। तत्र चेष्टायां काव्यलक्षणं न गच्छेत्। तदर्थं शब्दशब्दस्य निवेशः कृतः। एवं रमणीयार्थवाचकः शब्दः काव्यम् अथवा रमणीयार्थलक्षकः शब्दः काव्यम् अथवा रमणीयार्थव्यंजकः शब्दः काव्यम् इति वाचक लक्षक व्यंजकानाम् अन्यतमस्य निवेशे अव्याप्ति दोषः। यदि वाचक पदम निवेश्यते तर्हि लक्षके शब्दे अव्याप्तिः व्यंजके च अव्याप्तिः। अतः सामान्येन प्रतिपादक शब्दः उपात्तः। तो प्रतिपादक शब्दस्य अर्थः बोधकः। रमणीयस्य अर्थस्य बोधकः यः वर्तते शब्दः स एव काव्यशब्देन वाच्यः इत्यर्थः। अत्र यदि अर्थपदं न उच्यते तदा स्वरूपं भविष्यति रमणीय प्रतिपादकः शब्दः। तदा अयमपि अर्थः भवितुम् अर्हति
यत रमणीयस्य शब्दस्य प्रतिपादकः यः वर्तते शब्दः, तो शब्दः वर्तते अत्र व्याकरणम्। व्याकरणेन रमणीयशब्दः साध्यते। तव्यत्तव्यानीयरः इति सूत्रे काव्यलक्षणस्य अतिव्याप्तिः स्यात्। यतो हि अर्थपदस्य अत्र उपादानं न वर्तते, तदा अर्थः भवति रमणीयस्य प्रतिपादकः, अर्थात रमणीय शब्दस्य अयमपि अर्थः यत्र विवक्षितो भवितुम् अर्हति। तो रमणीय शब्दस्य बोधकः, साधुत्वेन बोधकः यः शब्दः वर्तते तव्यत्तव्यानीयरः इति सूत्ररूपः यः शब्दः, तत्रापि लक्षणस्य अतिप्रसङ्गः। अतः अर्थपदं तत्र उपात्तम्। एवं अर्थप्रतिपादकः शब्दः इत्येव यदा उच्यते, तदा अन्यत्र सर्वेषु वाक्येषु सार्थकेषु वाक्येषु अतिव्याप्तिः स्यात्। अतः अर्थशब्दस्य रमणीय इति विशेषणं प्रत्तम्। अर्थः कीदृशः भवेत्? अर्थः रमणीयः भवेत्। लोके रमणीय शब्दस्य प्रयोगः तस्य वस्तुनः कृते, तस्य अर्थस्य कृते भवति यस्य ज्ञानेन आनन्दः जायते। अतएव सुंदरं वस्तु दृष्ट्वा आनन्दस्य अनुभूतिः लोके प्रसिद्धा वर्तते। तर्हि रमणीय शब्दस्य लोक प्रसिद्धः अर्थः भवति आनंदजनकः अर्थः। यस्य अर्थस्य ज्ञानेन आनन्दः भवति सोऽर्थः रमणीयः। तर्हि अस्य लक्षणं संपन्नम्, अस्य लक्षणवाक्यस्य निष्कर्षः भवति यस्य ज्ञानेन आनन्दः जायते तस्य अर्थस्य प्रतिपादकः बोधकः शब्दः काव्यं वर्तते। अर्थात आनंदजनक ज्ञान विषयार्थ प्रतिपादकः शब्दः काव्यम्। यदि रमणीय शब्दस्य लोकप्रसिद्धः अयम् अर्थः विवक्षितः मन्यते, तदा अति व्याप्ति दोषो भवति। धनं ते शतं ते दास्यामि, सहस्रं ते दास्यामि। तो सहस्रदान रूपः यह अर्थः वर्तते, तस्य ज्ञानेन आनन्दः जन्यते। अतः आनन्दस्य जनकं यत् वर्तते ज्ञानं, तस्य विषयः यः वर्तते सहस्रदान रूपः अर्थः, तस्य प्रतिपादकः शब्दः सहस्रं ते दास्यामि इति वाक्यरूपः वर्तते। अतः अस्मिन् वाक्येपि
काव्यलक्षणस्य अतिप्रसंगः स्यात्। अतः रमणीयपदेन कः अर्थः यत्र ग्राह्यः इति विचारणीयं वर्तते। इदानीं यावत् लक्षणं संपन्नम् आनंद जनक ज्ञान विषयार्थ प्रतिपादकः शब्दः काव्यम्, किन्तु अस्य सतं ते दास्यामि इत्यादि वाक्ये अतिव्याप्तिः जाता। अतः रमणीयतायाः परिष्कारः पंडितराजेन अग्रे विधीयते। स परिष्कारः वर्तते रमणीयता च लोकोत्तरा ह्लाद जनक ज्ञान गोचरता। रमणीय पदार्थः स एव अत्र विवक्षितः यः लोकोत्तरस्य आह्लादस्य आनन्दस्य जनकं वर्तते यत् ज्ञानं तस्य विषयः अर्थः अत्र रमणीयपदेन विवक्षितः। कविसम्मतः अर्थः यत्र विवक्षितः। रम्या रामायणी कथा इत्यत्र रम्यपदस्य प्रयोगः माघेन क्षणे क्षणे यन्नवतामुपैति तदेव रूपं रमणीयतायाः इति रमणीयपदार्थः माघेन सूचितः। स एव मन्ये अत्र पंडितराजेन गृहीतः। यः पदार्थः लोकसिद्धः सहस्रदानरूपः सहस्रप्राप्तिरूपः यः अर्थः सः आनंदजनक ज्ञानस्य विषयस्तु भवति, किन्तु पुनः पुनः यदि तदेव वाक्यम् उच्चार्यते स एव अर्थः ज्ञायते तदा आनंदजनने ह्रासः भवति। अन्तिमक्षणे अन्ते एवं भवति आनन्दः न भवति तस्यार्थस्य ज्ञानेन। किन्तु कविप्रतिपाद्याः ये रामचरितादयः सन्ति तेषां भूयो भूयो दर्शनेन भूयो भूयो ज्ञानेन कश्चन लोकोत्तरः आह्लादः जायते एव। तत्र कविप्रतिपाद्येषु अर्थेषु क्षण नवत्वं तिष्ठति। तो क्षणे क्षणे यः नवनवत्वं प्राप्नोति अर्थः स एव अत्र रमणीयशब्देन विवक्षितः। तर्हि अस्य काव्यलक्षणस्य द्वितीयः परिष्कारः जायते यत् लोकोत्तरा ह्लादजनक ज्ञान विषयार्थ प्रतिपादकः शब्दः वर्तते काव्यम्। काव्यशब्देन स शब्दः अत्र वाच्यः। अत्र पुनः आह्लादे यद् वर्तते लोकोत्तरत्वं तत् लोकोत्तरत्वं कीदृशं वर्तते? सातिशयं वर्तते, निरतिशयं वा वर्तते? यदि सातिशयं लोकोत्तरत्वम् आह्लादे स्वीक्रियते तदा पि अतिव्याप्तिः प्राप्नोति। सातिशयः आनन्दः
लोक सिद्धः यदि शतदानस्य वार्तां कश्चित् शृणोति ततः अपि आनन्दः जायते और सहस्रदानस्य वार्तां यदा कश्चित् शृणोति तदा तत्र अधिकः आनन्दः जायते। अतः पूर्ववर्ती यः आनन्दः वर्तते स सातिशयः वर्तते। तो सातिशयत्वं यदि यत्र विवक्षितं तर्हि सातिशयानंद जनकार्थ प्रतिपादकेषु लौकिकवाक्येषु काव्यलक्षणस्य अतिव्याप्तिः प्राप्नोति। यदि निरतिशयः आनन्दः विवक्षितः तर्हि निरतिशयानंद प्रतिपादकं वाक्यं वर्तते वेदान्तवाक्यं तत्त्वमसि इति वाक्यं तत्रापि काव्यलक्षणस्य अतिव्याप्तिः स्यात्। अतः लोकोत्तरत्वं परिष्क्रियते कि लोकोत्तरत्वं च आह्लादगतः चमत्कारत्वापरपर्यायः अनुभवसाक्षिकः जातिविशेषः। आह्लादे लोकोत्तरत्वं नाम जातिविशेषः वर्तते। यथा घटपटादिषु घटत्वादयः जातिविशेषाः सन्ति तथैव आह्लादगतः जातिविशेषः वर्तते लोकोत्तरत्वम्। अत्र लोकोत्तरत्वस्य अपरं नाम दीयते चमत्कारत्वम्। चमत्कारत्वं वर्तते अपरः पर्यायः यस्य सः। तो चमत्कारत्वनाम्नापि अयं लोकोत्तरत्वजातिविशेषः ज्ञायते व्यवह्रियते। आह्लादे यद् वर्तते चमत्कारत्वापरपर्यायः लोकोत्तरत्वजातिविशेषः तत्र प्रमाणं किं वर्तते? तत्र अनुभवः प्रमाणं वर्तते। कस्य अनुभवः? तर्हि सहृदयानाम् अनुभवः। रसे सारः चमत्कारः सर्वत्राप्यनुभूयते इत्यादि तत्र प्रतिपादितं वर्तते साहित्यदर्पणे। एवं सहृदयानुभवसिद्धः चमत्कारत्वजातिविशेषः एव अत्र आह्लादे लोकोत्तरत्वपदेन उक्तम्। तो चमत्कारत्वं लोकोत्तरत्वं च पर्यायवाचिनौ शब्दौ। एवं लोकोत्तराह्लादः अथवा चमत्कारः एक एव अर्थः वर्तते। चमत्कार शब्दस्य अर्थः स्वयमेव पंडितराजेन उपमालंकारप्रकरणे निरूपितः चमत्कृतिरानन्दविशेषः। अस्मिन् आनन्दे विशेषो नाम काव्यार्थभावना जन्यत्वम् एव वर्तते। तो आनंद विशेषः एव लोकोत्तराह्लादः उच्यते, चमत्कारः उच्यते। एवं लोकोत्तरत्वस्य निरूपणं पंडितराजेन कृतम्। लोकोत्तरत्व चमत्कारत्वयोः पर्यायत्वम् अत्र सूचितम्। अतः अग्रे काव्यलक्षणस्य यः परिष्कारः विधीयते तत्र चमत्कार शब्दस्य एव प्रयोगः कृतः। तच्चमत्कार शब्दस्य प्रयोगः भवेत् अथवा
लोकोत्तराह्लाद शब्दस्य प्रयोगः भवेत्, अर्थः एक एव वर्तते। इदानीं काव्यलक्षणस्य द्वितीयः यः परिष्कारः वर्तते, स द्वितीयः परिष्कारः सम्पन्नः लोकोत्तराह्लाद जनक ज्ञान विषयार्थ प्रतिपादकः शब्दः काव्यम्। रमणीयार्थ प्रतिपादकः शब्दः काव्यं। यत्र रमणीय पदं यत् प्रयुक्तं तत् रमणीय पदार्थः एव इदानीं परिष्कृतः वर्तते। तर्हि रमणीयार्थ प्रतिपादकः शब्दः काव्यम् इति तु मूलस्थं वाक्यं वर्तते एव। तर्हि प्रथमं वाक्यं कल्पनीयं ज्ञान विषयार्थ प्रतिपादकः शब्दः काव्यं। तत्र दोषः जातः, अतः लोकोत्तराह्लादजनक ज्ञान विषयार्थ प्रतिपादकः शब्दः काव्यम्, अथवा चमत्कारजनक ज्ञान विषयार्थ प्रतिपादक शब्दः काव्यम्। यस्य अर्थस्य ज्ञानेन लोकोत्तरः आह्लादः जन्यते, स एवार्थः अत्र रमणीयपदेन विवक्षितः इति तात्पर्यम्। एवं त्रयः ये परिष्काराः पंडितराजेन अग्रे प्रदर्शिताः, ततः प्राक् काव्यलक्षणस्य एवं द्वौ परिष्कारौ सिद्ध्यतः। तत्र द्वितीयः परिष्कारः यः मया उक्तः, तत्र ज्ञानपदस्य सन्निवेशः वर्तते। चमत्कारजनक ज्ञान विषयार्थ प्रतिपादकः शब्दः काव्यम् इति। अत्र ज्ञानपदस्य प्रयोगे अति व्याप्तिदोषः भवति। कुत्र यत्र ज्ञानं समूहालंबनात्मकम् अपि भवति। यथा घटपटौ, अत्र घटपट समूह विषयकं ज्ञानं नाना विशेष्यतावगाहि ज्ञानं वर्तते। एतत् उच्यते समूहालंबनात्मकं ज्ञानम्। अत्र यदि रमणीयार्थस्य भावना क्रियते, तदानीमेव कदाचित् यदि घटपटादिरूपस्य अरमणीयार्थस्य अपि ज्ञानं भवति, तर्हि काव्येतर वाक्य प्रतिपाद्यार्थो भय विषयकं यत् ज्ञानं वर्तते, अस्मिन् ज्ञाने काव्यार्थ विषयकत्वेन आह्लादजनकत्वं भवति, लोकोत्तराह्लादजनकत्वं। तथैव अस्य समूहालंबनात्मक ज्ञानस्य विषयः घटः अस्ति, पटः अस्ति इति वाक्येन प्रतिपादितः घटपटादिरूपार्थः अपि विषयः भवति। तर्हि समूहालंबनात्मकं यत् ज्ञानं वर्तते काव्यार्थ विषयकत्वेन लोकोत्तराह्लादस्य जनकं, तस्य ज्ञानस्य विषयता यथा काव्यपदार्थे भवति, तथैव काव्येतरपदार्थेपि भवति। अतः लोकोत्तराह्लादजनक ज्ञान
ज्ञानस्य समूहालम्बनात्मकज्ञानस्य विषयः यः वर्तते घटपटादिरूपः पदार्थः तस्य प्रतिपादकं यत् वर्तते घटोऽस्ति पटोऽस्ति इत्यादि वाक्यं तत्रापि काव्यलक्षणस्य अतिप्रसंगः स्यात्। अतः ज्ञानपदं न निवेशनीयं। ज्ञानस्य समूहालम्बनात्मकत्वादपि समूहः अपि अस्य विषयः भवति। अतः ज्ञानपदं परिहृतं पंडितराजेन और ततः ये त्रयः परिष्काराः काव्यलक्षणस्य कृताः तत्र प्रथमः परिष्कारः कृतः चमत्कारजनक भावना विषयार्थ प्रतिपादक शब्दत्वं काव्यत्वम्। अत्र लोकोत्तराह्लाद इत्यस्य स्थाने पर्यायत्वेन चमत्कार शब्दस्य प्रयोगः कृतः वर्तते। ज्ञानपदं विहाय भावनापदम् अत्र सन्निवेशितम्। भावना च का इति पूर्वं प्रतिपादितं वर्तते यत् कारणं च तदवच्छिन्ने भावना विशेषः पुनः पुनः अनुसंधानात्मा। प्रतिपाद्यस्य अर्थस्य पुनः पुनः अनुसंधानं स्मृतिरूप ज्ञान प्रवाहः एव अत्र भावनापदेन विवक्षितः। भावना ज्ञानं तु कदाचित् समूहालम्बनात्मकं भवितुम् अर्हति, किन्तु भावना पुनः पुनः अनुसंधान रूपा वर्तते। यदा यदा अनुसंधानं क्रियते काव्यार्थस्य तदा तदा एव घटपटाद्यर्थोऽपि विषयः भवेत् इत्यत्र नियमः न वर्तते। अतः भावनापदस्य निवेशः कृतः। तर्हि लक्षणं जातं चमत्कारजनकः जनिका। चमत्कारस्य जनिका या वर्तते भावना, तस्याः विषयः यः वर्तते अर्थः, तस्य अर्थस्य प्रतिपादकः बोधकः यः वर्तते शब्दः स काव्यं काव्यपदेन वाच्यं और शब्दत्वं काव्यत्वपदेन वाच्यम् इति अस्याः पंक्तेः भवति अर्थः। अत्रापि परिष्कारे कश्चन दोषः वर्तते। टीकाकाराः वदन्ति यत् क्वचन भावनायामपि काव्येतरार्थ पदार्थोपि विषयी भवेत्। भावनापि कदाचित् समूहालम्बनात्मिका स्यात्। तर्हि ज्ञानपदं विहाय भावनापदनिवेशस्य भावनापदनिवेशः यः कृतः तस्मिन् कृतेपि स एव दोषः। अतः प्रथमे परिष्कारे अरुचिः वर्तते पंडितराज जगन्नाथस्य। अतः द्वितीयं परिष्कारं स करोति यत् प्रतिपादितार्थ विषयक भावनात्वं चमत्कारजनकतावच्छेदकं तत्त्वम्। अत्र एवं विचारणीयं, भावना या भवति
सा त्रिविधा भवति। कदाचित् सा काव्यार्थमात्रविषया भावना भवति, कदाचित् सा काव्येतरार्थमात्रविषया भावना भवति और कदाचित् च काव्यार्थ तदितरार्थ विषया भावना भवति। भावनायाः विषयः कदाचन काव्यप्रतिपाद्यः एव अर्थः भवति, कदाचन अकाव्यवाक्यप्रतिपाद्यः अर्थः भवति, कदाचन च समूहालम्बनात्मिका यदि भावना स्वीक्रियते तदा उभयार्थ विषया एषा भावना भवति। अतः द्वितीयः परिष्कारः यत्र विहितः वर्तते, अस्य अभिप्रायः अस्ति येन शब्देन प्रतिपाद्यस्य अर्थस्य सर्वाः भावनाः चमत्कारजनिकाः भवन्ति, तस्य एव अर्थस्य प्रतिपादकः शब्दः काव्यम्। तो काव्य प्रतिपाद्यः यः अर्थः वर्तते तस्य अर्थस्य यावत्यः भावनाः भवन्ति तावत्यः सर्वाः भावनाः चमत्कारजनिकाः भवन्ति। किन्तु घटपटार्थ विषया या भावना भवति सा तदैव चमत्कारजनिका भवति यदा सा भावना काव्यार्थम् अपि विषयीकरोति। स्वतंत्रा या वर्तते घटपटार्थ भावना तस्यां चमत्कारजनकत्वं नास्ति। एवं घटपटाद्यार्थाः ये विराजन्ते तेषां सर्वाः भावनाः चमत्कारजनिकाः न भवन्ति। काव्यप्रतिपाद्यार्थ विषयाः सर्वाः भावनाः चमत्कार जनिकाः भवन्ति। अतः तत्र लक्षणस्य अतिप्रसंगः नास्ति। अत्र शब्दार्थदृष्ट्या विचारणीयम्। भावना वर्तते चमत्कारस्य लोकोत्तराह्लादस्य वा जनिका वर्तते। तत्र वर्तते जनकता। तो जनकतायाः अवच्छेदकः भवति अर्थः। तो जनकतायाः भावनानिष्ठा या जनकता वर्तते तस्याः अवच्छेदकः अर्थः यदि भवेत् तर्हि भावनात्वं भवेत्। यथा दण्डनिष्ठ कारणता निरूपिता या घटनिष्ठा कार्यता भवति तस्याः कार्यतायाः अवच्छेदकं घटत्वं भवति, तथैव अत्र चमत्कारनिष्ठा या वर्तते जन्यता तन्निरूपिता जनकता या वर्तते भावनायां तस्याः जनकतायाः अवच्छेदकः कः धर्मः भवेत्। तो यदि भवेत् तर्हि भावनात्वं भवेत्। किन्तु अवच्छेदकः धर्मः स एव भवति यः अन्यूनानतिरिक्तवृत्तिः भवति। भावनात्वं केवलं भावनात्वं चमत्कारजनकतायाः अवच्छेदकं भवितुं नार्हति। यतो हि घटपटार्थ विषया काव्येतरार्थ विषया या वर्तते भावना तस्यामपि भावनात्वं भवति, किन्तु तत्र चमत्कारजनकता नास्ति। अतः भावनात्वस्य चमत्कारजनकतायाः अभावस्य स्थलेपि विद्यमानत्वेन केवलं भावनात्वम् अत्र चमत्कारजनकतायाः अवच्छेदकं भवितुं नार्हति। तर्हि कीदृशं भावनात्वम् अत्र चमत्कारजनकतायाः अवच्छेदकं भवेत्।
तो यस्यां भावनायां काव्यार्थ विषयकत्वं भवेत्, तो येन शब्देन, अत्र यत् शब्देन यत् पदेन शब्दः ग्राह्यः, तो येन शब्देन, यदि शब्दस्यापि उच्चारणभेदात् भेदः मन्यते तर्हि यादृश्या आनुपूर्व्या अवच्छिन्नेन शब्देन इति अर्थः कर्तव्यः। यत् शब्देन यत्र ग्राह्यः आनुपूर्वी विशेषावच्छिन्नः शब्दः यत् पदेन ग्राह्यः, और यदि उच्चारण भेदः न स्वीक्रियते तर्हि येन शब्देन, अत्र तो यत्किमपि भवतु, तो येन शब्देन प्रतिपादितः बोधितः अर्थः वर्तते विषयः यस्याः, सा भावना वर्तते यत् प्रतिपादितार्थ विषयिका, और तस् विषयिका वर्तते। तब भावनायाम अत्र यत् प्रतिपादितार्थ विषयकत्वं नामकः धर्मः आगतः। तो यत् प्रतिपादितार्थ विषयकत्व नामकः भावनागतः यह धर्मः वर्तते, स कः अस्ति? स तु वस्तुतः काव्यार्थनिष्ठ विषयता निरूपितं विषयित्वम् एव भावनायां वर्तते। तो यत् प्रतिपादितार्थ विषयकत्व धर्मेण, अर्थात यत् प्रतिपादितार्थ निष्ठ विषयता निरूपित विषयित्वं यस्यां भावनायां भवति तेन विषयित्वेन विशिष्टः यः भावनात्वरूपः धर्मः स एव चमत्कारजनकतायाः अवच्छेदकः अत्र भवितुम् अर्हति। तो यत् प्रतिपादितार्थ विषयकत्व विशिष्ट भावनागतं भावनात्वं चमत्कारजनकतायाः अवच्छेदकं भवति तत्प्रतिपादितार्थ तदर्थ प्रतिपादकः यः वर्तते शब्दः, स एव शब्दः अत्र काव्यत्वेन स्वीकर्तुं शक्यते। तो यत् प्रतिपादितार्थ निरूपित विषयित्व विशिष्टं भावनात्वं भावनागतं भावनात्वं चमत्कारजनकतायाः अवच्छेदकं भवति। तो यत् प्रतिपादितार्थ विषयक भावनात्वं चमत्कारजनकतायाः अवच्छेदकं भवति। तो यत् तदोः नित्यः सम्बन्धः, तो यत् पदेन शब्दः गृहीतः तर्हि अत्र तत्त्वं तत्पदेन तत्र तत्शब्दत्वम् एव ग्राह्यम्। तो फलितः अर्थः जातः यत् यस्य येन प्रतिपादितस्य अर्थस्य सर्वाः भावनाः चमत्कारजनिकाः भवन्ति, स एव शब्दः वर्तते काव्यम्। अत्र द्वितीय परिष्कारे यत् प्रतिपादितार्थ विषयकत्व विशिष्टं भावनात्वं चमत्कारजनकतायाः अवच्छेदकत्वेन निवेशितम्। अत्र यदि सूक्ष्मरूपेण विचारः क्रियते तर्हि इदं फलति यत् भावनागतं यत् वर्तते भावनात्वं तच्चमत्कारजनकतायाः अवच्छेदकं तदेव भवति। यदि यदर्थविषयकत्वेन विशिष्टं भवति तर्हि भावनात्वस्य अवच्छेदकता कथं स्वीकरणीया? भावनात्वं वस्तुतः अवच्छेदकत्वेन न स्वीकरणीयम्, अपितु
अर्थः एव तत्र चमत्कारजनकतायाः अवच्छेदकत्वेन निवेशनीयः। अर्थे एव किमपि वैशिष्ट्यं वर्तते यत् कारणात् भावनानिष्ठं भावनात्वम् अवच्छेदकं भवति। अतः तृतीयः यः परिष्कारः क्रियते तस्मिन् तृतीये परिष्कारे अर्थः एव चमत्कारजनकतायाः अवच्छेदकत्वेन निवेशितः। अर्थः भावनायां विषयता संबंधेन विषयितारूप स्वरूप संबंधेन वा भावनायां तिष्ठति। अतः और चमत्कारजनकता या वर्तते सापि तत्रैव भावनायां तिष्ठति। तर्हि एवं अभिप्रायः कर्तव्यः कि यत् प्रतिपादितार्थः चमत्कारजनकतायाः अवच्छेदकः भवति विषयता संबंधेन, तस्य अर्थस्य स एव शब्दः काव्यत्वेन स्वीकर्तुं शक्यः। तद्वितीय परिष्कारे वस्तुतः भावनात्वनिवेशे तथा तात्पर्यं नास्ति, अर्थः एव वस्तुतः चमत्कारजनकतायाः अवच्छेदकत्वेन स्वीकरणीयः। अमुम् एव अभिप्रायं स्वीकृत्य तृतीयः परिष्कारः तत्र कृतः। द्वितीये परिष्कारे यत् तत्पदयोः प्रयोगात् अननुगमं मन्यन्ते केचन, तत्कारणात् तृतीय परिष्कारस्य अवतारः कृतः वर्तते। तत्र तृतीयः परिष्कारः वर्तते स्वविशिष्ट जनकतावच्छेदकार्थ प्रतिपादकता संसर्गेण चमत्कारत्ववत्वं काव्यत्वम्। अत्र लक्षणं लघुजातं, तत्त्वं यत्र तत्शब्देन शब्दः ग्राह्यः। यदि शब्दः न गृह्यते तदा तु चेष्टायाम् अतिव्याप्तिः स्यात्। चेष्टायाम् अतिव्याप्तिं वारयितुम् एव पूर्वस्मिन् लक्षणे शब्दस्य निवेशः कृतः। अतः प्रसंगप्राप्तः अत्र शब्दः एव वर्तते। तो अत्र तत्त्वम् अत्र तत्शब्देन शब्दः ग्राह्यः। तर्हि तच्छब्दत्वं काव्यत्वम्। तो लक्षणं संपन्नं चमत्कारत्ववान् शब्दः काव्यम्। चमत्कारत्ववान् शब्दः काव्यम् और चमत्कारत्ववच्छब्दत्वं काव्यत्वम्। तो लक्षणं यत्र लघीयः वर्तते, यस्मिन् शब्दे चमत्कारत्वं तिष्ठति स एव शब्दः काव्यम्। तर्हि अत्र चमत्कारत्ववत्वं शब्दे केन संबंधेन भवति तत्र संबंधः उक्तः। तो इदं लक्षणं तृतीयः यः परिष्कारः वर्तते स संसर्गविधेया वर्तते। पूर्वतनाः ये परिष्काराः आसन् ते तत्र प्रकारविधेया आसन्। यत्र पूर्वं प्रकारः विशेषणम् उच्यते तदनन्तरं विशेष्यं च उच्यते। और अत्र तु लघीयः लक्षणं कृतं। मध्यवर्तिनः ये पदार्थाः सन्ति तेषां संसर्गत्वं स्वीकृतं। तो चमत्कारत्ववत्वं शब्दे आगच्छति
स्वविशिष्ट जनकतावच्छेदकार्थ प्रतिपादकता संसर्गेण। अत्र टीकाकाराः वदन्ति स्वशब्देन चमत्कारत्वं ग्राह्यं। तो स्वेन चमत्कारत्वेन विशिष्टः वर्तते, समवाय संबंधेन वैशिष्ट्यं वर्तते कुत्र चमत्कारे। तर्हि स्वविशिष्ट शब्दस्य अर्थः जातः चमत्कारः। तस्वेन चमत्कारत्वेन विशिष्टः यः वर्तते चमत्कारः, तस्य चमत्कारस्य जनकता। तो चमत्कारः भवति जन्यः, तन्निष्ठा वर्तते जन्यता, तेन निरूपिता जनकता कुत्र वर्तते। तो जनकता यत्र भावना निष्ठा एव ग्राह्या। तो स्वविशिष्टस्य चमत्कारस्य जनकता या वर्तते भावना निष्ठा, तस्यां भावनायां विषयता संबंधेन अवच्छेदकः यः वर्तते अर्थः, तस्य अर्थस्य प्रतिपादकता बोधकता आगच्छति शब्दे। तस्वशब्देन तत्र चमत्कारत्वं गृहीतं, तस्वशब्दवाच्यं यत् वर्तते तत्र चमत्कारत्वं, तच्चमत्कारत्वम् अनेन संबंधेन शब्दे आयातम्। अतः चमत्कारत्ववान् शब्दः काव्यं, चमत्कारत्ववच्छब्दत्वं काव्यत्वम् इति तृतीय परिष्कारः निष्कर्षरूपेण अवगम्यते। अत्र यः तृतीयः परिष्कारः वर्तते तत्रापि कश्चन दोषः वर्तते, तं दोषम् उक्त्वा विरम्यते पश्चात्। अत्र व्यवहारः भवति चमत्कारवत् भवति काव्यं। तो अनेन व्यवहारेण प्रतीयते यत् चमत्कारवान् शब्दः काव्यं। तो चमत्कारवान् शब्दः काव्यम् एतादृशं लक्षणं कर्तव्यम् आसीत्। व्यवहारः वृत्तिनियामकः, तस्य सम्बन्धस्य वृत्तिनियामकः व्यवहारः नास्ति। कश्चिदपि न वदति यत् चमत्कारत्ववान् भवति शब्दः, अपि तु व्यवहारः भवति चमत्कारी वर्तते अयं शब्दः, चमत्कारवान् अयं वर्तते शब्दः, चमत्कारवत् भवति काव्यं। तो व्यवहाराभावेन स्वविशिष्ट जनकतावच्छेदकार्थ प्रातिपादकता रूपः यः सम्बन्धः वर्तते, तस्य परंपरा संबंधस्य संबंधत्वे नियामकाभावात् प्रमाणं नास्ति। अतः तृतीयः परिष्कारः एवं कर्तव्यः आसीत्। तो स्वविशिष्ट शब्दः अपि न देयः यदि, तर्हि केवलं वक्तव्यम् आसीत् चमत्कार जनकतावच्छेदकार्थ प्रतिपादकता संबंधेन चमत्कारवत्वं काव्यत्वम्। अत्र एकं त्वपदं यत् वर्तते तत् एकं त्वपदम् अपसारणीयम् आसीत्, किन्तु सर्वत्र रसगंगाधरे तादृशः एव पाठः लभ्यते। एवं स्वविशिष्ट शब्दस्य स्थाने चमत्कार शब्दस्य प्रयोगः कर्तव्यः। अथवा यदि स्वशब्देन चमत्कारः एव ग्राह्यः, तो चमत्कारेण विशिष्टा वर्तते जनकता।
तो कथम वर्तते चमत्कारेण विशिष्टा, तो स्वनिष्ठ जन्यता निरूपकत्व संबंधेन भावना निष्ठाया वर्तते जनकता, सा चमत्कारेण विशिष्टा भवितुम अर्हति। तो एवं विधा अर्थः कर्तुं शक्यते। तर्हि रसगंगाधरे काव्यस्वरूपं यत् प्रतिपादितं तत् यदि पुनः सिंहावलोकनेन पश्यामः तर्हि भवति रमणीयार्थ प्रतिपादकः शब्दः काव्यम् इति तु मूलं वर्तते एव। तदनन्तरं पूर्वपक्षरूपेण एकम् इदं लक्षणं सम्पन्नं भवति, आह्लादजनक ज्ञान विषयार्थ प्रतिपादकः शब्दः काव्यं। तर्हि यत्र दोषः जातः, अतः पुनः द्वितीयं वाक्यं निर्मातव्यं, लोकोत्तराह्लादजनक ज्ञान विषयार्थ प्रतिपादकः शब्दः काव्यम, अर्थात चमत्कारजनक ज्ञान विषयार्थ प्रतिपादकः शब्दः काव्यम इति स्वीकरणीयम्। पुनः ज्ञानपदं यदि अपसार्यते तर्हि भवति लोकोत्तराह्लाद जनक भावना विषयार्थ प्रतिपादक शब्दः काव्यम, अर्थात चमत्कार जनक भावना विषयार्थ प्रतिपादकः शब्दः काव्यम। पुनः तृतीयः परिष्कारः जायते यत् येन शब्देन प्रतिपादितस्य अर्थस्य सर्वाः भावनाः चमत्कारजनिकाः भवन्ति, तस्य अर्थस्य प्रतिपादकः शब्दः वाक्यं काव्यं वर्तते। एवं स्वविशिष्टजनकतावच्छेदकार्थ प्रतिपादकता संसर्गेण चमत्कारत्ववत् शब्दत्वं काव्यम्, अर्थात चमत्कारत्ववान् शब्दः काव्यम् इति तृतीय परिष्कारः निष्पन्नः तत्र ग्रंथदृशा। और अंतिमः टीकाकाराः यथा रसचंद्रिकादौ वर्णितं वर्तते, सम्यगेव वर्तते टीकाकारस्य मतं, तत्र चमत्कारवान् शब्दः काव्यम्, और चमत्कारवत्वं यद् वर्तते तच्छब्दे स्वजनकतावच्छेदकार्थ प्रतिपादकता संसर्गेण चमत्कारवत्वं शब्दे ग्राह्यम्। तो एतादृशं यद् विवेचनं तत्र वर्तते तत् मया अत्र प्रतिपादितम्। अत्र किं मया प्रतिपादितं, किं त्यक्तं, किम् अधिकम् उक्तम्, अत्र विषये भवन्तः सर्वे प्रमाणानि सन्ति। भवद्भिः अत्र वक्तुम् अवसरः मह्यं प्रदत्तः, अतः तदर्थम् आभारं प्रकटयन् अहं विरमामि।